इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचको युवराज भट्टराय। आदौ मुख्य वार्ताः। प्रशासनेन समस्तेऽपि देशे चिकित्सकीय प्राणवायोः आपूर्ति संवर्धनार्थं तीव्रीकृतः प्रयासः। उर्वरक संयन्त्राणि प्रतिदिनं 50 मेट्रिक टनमितं चिकित्सकीय प्राणवायुम् उपपादयिष्यन्ति। निखिलेऽपि देशे 78 लक्षोत्तर 14 कोट्यधिकेभ्य जनेभ्य कोविड सूच्यौषधम् अस्ति प्रदत्तम्। विगत 24 होरासु 160 सहस्रोत्तर 2 लक्षाधिकाः कोविड संक्रमिताः जनाः सन्ति स्वस्थीभूताः। देशे ह्यः 60 सहस्रोत्तर 3 लक्षाधिकाः नूतनाः जनाः संक्रमिताः पुष्टीभूताः। भारतीय आयुर्विज्ञान अनुसन्धान परिषदा महामारी प्रकोपं निध्याय कोविड परीक्षण सौविध्योपपादन संवर्धनस्य परीक्षणस्य नूतन समाधान उपपादनस्य च प्रयासः तीव्रीकृतः। केन्द्रेण राज्येभ्य केन्द्रशासित प्रदेशेभ्यश्च प्रायः 16 कोटिमितानि कोविड सूच्यौषधानि निःशुल्कम् उपपादितानि। प्रशासनेन अप्रैल 27 राष्ट्रिय राजधानी क्षेत्र दिल्ली संशोधनाधिनियम प्रवर्तनस्य अधिसूचना प्रख्यापिता। असमे अद्य प्रभाते 10.4 षण्मितः तीव्रतायुतः भूकम्पोऽनुभूतः। न कापि जनधन क्षतिः सूच्यते। अपि च आईपीएल क्रिकेट क्रीडायाम् अद्य सायं चेन्नई सुपर किंग्स दलस्य सनराइजर्स हैदराबाद दलस्य च मध्ये भविष्यति संघट्टः। वार्ताः विशदीकृत्य। प्रिय श्रोतारः, समस्तेऽपि देशे पुनः समेधमानेन विकराल कोरोना संक्रमणेन जनसामान्याः भयाकुलाः दरीदृश्यन्ते। अतः भवन्तः प्रार्थ्यन्ते यत् सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, असावधानतां नैवाचरन्तु, सहैव सुरक्षायाः संकल्पत्रयं नूनमेव परिपालयन्तु। मुखावरकं सन्धारयन्तु, दैहिक दौर्यं परिपालयन्तु, पाणिपादं च यथा समयं प्रक्षालयन्तु, औषधमपि सावधानतापि। प्रशासनेन समस्तेऽपि देशे ऑक्सीजन इति प्राणवायु सम्पूर्ति समस्यां समाधातुं प्रयासाः तीव्रीकृताः सन्ति। केन्द्र प्रशासनेन 10 मेट्रिक टन क्षमतायुतानि, 20 मेट्रिक टन क्षमतायुतानि च 20 संख्याकानि क्रायोजेनिक टैंकर इति प्राणवायु वाहीयानानि आयाति कृतानि सन्ति। देशे प्राणवायु वाहीयानानां न्यूनतां समापयितुं इमानि वाहनानि विभिन्न राज्येभ्य आवंटितानि सन्ति। चिकित्सकीय प्राणवायोः परिवहनं वर्धयितुं एतानि क्रायोजेनिक कंटेनर वाहनानि आयाति कृतानि आसन्। मार्ग परिवहन राजमार्ग मन्त्रालयेन उद्योग आन्तरिक व्यापार संवर्धन विभागेन साकं परामृश्य एतानि वाहनानि मध्यप्रदेशस्य, उत्तरप्रदेशस्य, राजस्थानस्य, दिल्ल्याः, गुजरातस्य आपूर्तिकर्तृजनेभ्य सन्ति आवंटितानि। ब्रिटेन देशतः चिकित्सा सहायतायाः प्रथम पुटकं भारतम् अस्ति सम्प्राप्तम्। विदेश मन्त्रालयेन प्रोक्तं यत् अस्मिन् चिकित्सा सहाय्य पुटके 100 मितानि वेंटिलेटर इत्याख्यानि प्राणरक्षक यन्त्राणि, 95 मितानि च ऑक्सीजन कंसेंट्रेटर इति प्राणवायु यन्त्राणि अन्तर्भूतानि सन्ति। अमेरिका, फ्रांस, जर्मनी, इजराइल देशैः समेतैः यूरोपीय संघस्यापि भूरि राष्ट्रैः कोविड महामार्यां भारतस्य सहायतार्थं प्रतिश्रुतमस्ति। एतै देशैः प्रोक्तमस्ति यत् ते भारताय चिकित्सकीय प्राणवायुः, नैदानिक परीक्षण व्यवस्था, प्राणरक्षक यन्त्राणि, सुरक्षा कवचादीनि च उपपादयिष्यन्ते। राष्ट्रिय उर्वरक लिमिटेड इति समवायेन 4 चिकित्सकीय प्राणवायु संयन्त्राणां स्थापनस्य आदेशः प्रदत्तोऽस्ति। संयन्त्रमिदं नोएडा, लखनऊ, गोरखपुर, भोपालेषु सर्वकारीय चिकित्सालयेषु संस्थापयिष्यन्ते। प्रत्येकमपि संयन्त्रेषु प्रतिदिनं 70 मितानां प्राणवायु भाण्डानां निर्माण क्षमता भविष्यति। भारते अद्यावधि 77 लक्षाधिक 14 कोटितोऽपि अधिकाः जनाः कोविड सूच्यौषधं साफल्येन स्वीकृतवन्तः, येषु 93 लक्ष प्रायाः जनाः स्वास्थ्य कर्मकराः अपि सम्मिलिताः सन्ति, येभ्यः कोविड सूच्यौषधं प्राथम्येन प्रदत्तम्। 61 लक्षमिताश्च जनाः वारद्वयमपि कोविड सूच्यौषधं स्वीकृतवन्तः। एतेष्वपि 22 लक्षाधिक 1 कोटिमिताः जनास्तु कोरोनायाः योद्धारः सन्ति।
ध्येयमस्ति यत् सूच्यौषधस्य अभियानमिदं विश्वस्य बृहत्तमं अभियानं वर्तते। अस्य अभियानस्य शुभारम्भः अस्य ख्रीष्टाब्दस्य जनवरी 16 जातः आसीत्। केन्द्रीय स्वास्थ्य मन्त्रालयेन निगदितं यत् विगत रात्रौ 8 यावत् एकस्मिन्नेव दिने 24,50,000 अधिक जनाः कोविड सूच्यौषधमिदं स्वीकृतवन्तः। 18 वर्षतः अधिक वयोयुतेभ्यः कोविड सूच्यौषधस्य प्रदानाय पञ्जीकरणस्य अद्य शुभारम्भोऽप्यजायत। सूच्यौषध लाभाय जनैः प्रथमं स्वस्य विवरणादिकं विभिन्न माध्यमेन पञ्जीकरणीयं भविष्यति। पञ्जीकरणमिदं विविधैः तन्त्रांशैः चरिष्णुतन्त्रैश्च कर्तुं प्रभविष्यन्ति जनाः। सहैव जनाः कोविन इत्यनेन चरिष्णुतन्त्रेण समं cowin.gov.in इति वेब फलके अपि आत्मानं पञ्जीकर्तुं प्रभविष्यन्ति। अनन्तरं सूच्यौषधं मई मासस्य प्रथम दिनांकतः प्रदास्यते। चरणेस्मिन्नपि पूर्ववत् केन्द्र सर्वकारस्य सर्वेषु सूच्यौषध केन्द्रेषु 18+ वयोयुतेभ्य जनेभ्य सूच्यौषधं प्रदास्यते। अभियानमिदं निःशुल्कमेव भविष्यति। सहैव 45 वर्षीयाः जनाश्चापि सूच्यौषधं प्राप्तुं शक्ष्यन्ति। तृतीय चरणे कोविड सूच्यौषध निर्मातारः निर्मितस्य औषधस्य अर्धमात्रा सर्वकाराय शेषं च स्वातन्त्र्येण विक्रयणाय बाध्याः भविष्यन्ति। प्रधानमन्त्री श्री नरेन्द्र मोदी आराष्ट्रे चिकित्सकीय आधारिक व्यवस्थां जवेन परिशोधयितुं निर्देशं प्रदत्तवान्। यः तेन उच्चाधिकारिभिः सह समनुष्ठिते समुपवेशने राष्ट्रे कोरोनायाः साम्प्रतिकीं विभीषिकाम् आलक्ष्य समीक्षात्मिकी परिचर्चापि विहिता। उपवेशनेऽस्मिन् अधिकारिभिः संसूचितं यत् आवश्यकताकुलेभ्यः राज्येभ्यः चिकित्सकीय प्राणवायोः आपूर्तिः अपि वरीवर्धितास्ति। उपवेशनेऽस्मिन् विज्ञापितं यत् विगतेषु 8 देशे तरल चिकित्सकीय प्राणवायोः दैनिक उत्पादनं 7,00,000 टनमिततो विवर्ध्य प्रायशः 9,00,000 टनात्मकं कृतमस्ति। प्रधानमन्त्रिणा अधिकारिणः विनिर्दिष्टः यत् ते PSA ऑक्सीजन इति प्राणवायोः संयन्त्रं यथाशीघ्रमेव समारभ्य राज्यसर्वकारैः सह च सम्मिल्य संक्रमितानां प्राणरक्षायाः कार्यं कुर्युः। देशे अद्य कोरोना संक्रमित रोगिणां संख्या संवर्धनदृशा नूतन कीर्तिमत्ता स्थापितास्ति। कोविड संक्रमणेन मृत्युमुपगतानामपि संख्या अद्य सर्वाधिका सम्प्राप्तास्ति। स्वास्थ्य मन्त्रालयानुसारेण विगते अहोरात्रे 3,50,000 अधिकाः नूतनाः जनाः संक्रमिताः पुष्टीभूताः। भारते कोविड महामार्याः आरम्भकालात् साम्प्रतं यावत् संख्येयम् एकदिवसीय संक्रमण दृष्ट्या सर्वातिशायिनी वर्तते। सम्प्रति देशे 78,31,00,000 कोविड संक्रमितानाम् उपचारः प्रचलति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ च newsonair चलदूरभाषीय चरिष्णुतन्त्रेऽपि श्रुतिगम्यो भविष्यति। भारतीय आयुर्विज्ञान परिषदानुसारि विगत 24 होरासु 17,50,000 प्रायानां जनानां परीक्षणम् अस्ति सञ्जातम्। इत्थं समग्रतया प्रायशः 28,50,000,000 जनानां परीक्षणम् अस्ति जातम्। प्रशासनेन अप्रैल 27 राष्ट्रिय राजधानी क्षेत्र दिल्ली संशोधनाधिनियम प्रवर्तनस्य अधिसूचना प्रख्यापिता। सम्प्रति राष्ट्रिय राजधानी क्षेत्रे दिल्ल्यां संशोधन अधिनियम क्रियान्वितः अस्ति। अतः परं कस्यापि अधिशासी कार्यान्वयनस्य कृते पूर्वं दिल्ली सर्वकारेण उपराज्यपालस्य परामर्शः स्वीकरणीयः भविष्यति। असमराज्ये अद्य प्रभाते तीव्रतमो भूकम्पोऽनुभूतः। अस्य भूकम्पस्य केन्द्रं मध्य असमस्थं तेजपुर मण्डलम् आसीत्। अस्य भूकम्पस्य तीव्रता भूकम्पमापकयन्त्रेण 10.4 मिता अवर्तत। गुजरात बिहारयो भूरि क्षेत्रेष्वपि भूकम्पोऽयम् अनुभूतः। सम्प्रति यावत् जनधनक्षतेः न कापि सूचना वर्तते। IPL इति क्रिकेट श्रृंखलायाम् अद्य दिल्ल्यां चेन्नई सुपर किंग्स इति दलस्य साम्मुख्यं सनराइजर्स हैदराबाद इति दलेन साकं भविष्यति। इयं स्पर्धा अद्य सायं 7:30 भविष्यति। इति वार्ताः।